इदं ब्रह्मासि त्वं साक्षादास्मादि नित्यं ऋतं वस्मे सत्यं वस्मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानोचान अवशिष्य अवपुरस्ताद अवदक्षिणास्ताद अवपश्चात्ताद अवदोत्तरात्ताद अवदोद्वात्ताद अवादरात्ताद सर्वतो मां पाहि पाहि समन्ताद ब्रह्मान्मयत्वं चिन्मयः वामानन्दमयत्वं ब्रह्ममयः त्वं सच्चिदानन्दादिदेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्रैलयमेष्यति सर्वं जगदिदं त्रयप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परमिदापदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं पूर्वमुच्चार्य अनुस्वार परधरः अर्घेन्दुरधितङ्करः भारेण रुद्धं येरस्तमनुष्यरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्त्यरूपम् बिन्दुरुद्धररूपम् नादसन्धानम् संहिता सन्धे सैता गणेन विद्या गणगर्षिः निजगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं वासमङ्कुशधारिणम् अभयं वरदं महत्ते विभ्राणं मूढगत्तयं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धानि लिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानगं विनं देवं जगत्कारणमच्युतम् आविर्भूतन्तर्ज्ञातो वृणे पुरुषात्मरम् एवं न्यायति यो नित्यं योगी योगिनां वरः नमो प्रातपदये नमो गणपतये नमः प्रमथपदये नमस्ते अस्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः एतदर्वशिवो यो धीरे सप्तभूयाय कल्पते सर्वविघ्नेनवेदते सर्वविघ्नेन प्रवाच्यते सपञ्चमहापावनोपपादकामुच्यते छायमदीयानो दिवसकृतं पापन्नाशयति रात्रधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातःप्रियं जानो पापो पापो भवति धर्मार्थकाममोक्षं च विन्दति इदमधर्मदीर्घमयुष्याय न ध्येयं यो यदि मोहास्यति समावीर्यं भवति सहस्रावर्धनाद्यं काममधीते छन्दमनेन साधयेत् अनेन गणपतिरभिषिञ्चते सदाग्नि भवते सर्वज्ञामनत्रं जपति सविद्यावान् भवति विद्याधर्मभाग्यं ब्रह्माद्याचरणं विद्यादे लभितेति कदाचनेति यो दूर्वाङ्गुरेण यजति सवै श्रवणो भवो भवति
यस्साध्यस्तविर्यजति सर्वं लभते अष्टौ ब्राह्मणा सम्यक् कारयित्वा सूर्यवज्रस्य भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा चत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सर्वविग्भवति य एवं वेद इत्युपनिषदे भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाख्यभरेत्राः श्रेयङ्गे दण्डवागं दत्तनोभिः यशेव देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्याख्यो हरिषणेमहे स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्गर्षणमूर्तिस्वरूपो योषामादित्यः परमपुरुषसहितो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे विनियोगः अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने दर्शनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढमधुमन्दात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करदलकरवृष्टाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वरुणे निरूढमधुमन्दात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय औषधे सर्वकृत्वात्मने अस्त्राय वने भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् आपादानवस्तदान्तभुवनब्रह्माण्डमाविस्फुरते ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णे निवासामृतैः हस्तोकापितमेकमीशमनिदं रुद्रानुवागाञ्जवन्ये ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहापतितैवरुजा वाजमाना भुजङ्गैः कण्ठे कालाकवर्ता कलितशशिकला चण्डगोदण्डहस्ताः यक्षा रुद्राक्षमाला प्रकटितविभवा साम्बवा मूर्तिवेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभा प्रयच्छन्ति सौख्यम् ॐ सम्भवे नमः संझमे मयस्तमे प्रियंजमे न कामश्चमे कामश्चमे सौमनसश्चमे भद्रंजमे श्रेयश्चमे वस्यश्चमे यशश्चमे भगश्चमे द्रविणंजमे गंगाजमे दत्ताजमे केमश्चमे दुदिश्चमे विश्वश्चमे महश्चमे संविश्चमे नात्रंजमे सूश्चमे प्रसूश्चमे श्रीरंजमे रयश्चमे ऋतंजमे नुतंजमे यक्ष्मंजमे नामयश्चमे जीवादिश्चमे दीर्घायुक्तंजमे नमिरंजमे भयंजमे सुगंधमे शयनंजमे सुराजमे सुविरंजमे ओम शांति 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 ओम नमो भगवते रुद्राय नमस्ते रुद्रमण्यवलोकनैर्नमे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः शिवतमा शिवं भगवते नमः शिवा सर्व्याय भगवया नो रुद्रमृगया हे रुद्र शिवा तनो रघोरापामगाशिने हयानस्तनुवासन्दमया गिरिसन्धाभिजागसी आगिरङ्गिरिसन्धास्ते विभक्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरुमागिगुंसे पुरुषं जगते नमजसा स्वागिरिसाच्चावदामसे यदा न सर्वविद्यगतयक्ष्मगुं सुमना असदे यमो जलति भक्ता प्रथमो देव्य
हरे गश्च सर्वान् ब्रह्मयन् सर्वास्तयातु धान्यः रुद्राभिलो विश्वस्रदासहस्रतो वैशाखं देवयीमहे उदयनं गोपादृशन्नदृशन्मुदाहार्यः नमो अस्तु नीलग्रीवाय सहस्राक्षाय विदुषे जगन्वनस्तु भयोरात्रियोर्जा अवदद्यतनुस्त्वं सहस्राक्षसधेधुये विज्जन्तरङ्गपर्दिनो विशल्यो बालवागुङ्गुदा याते हेतर्वेणुत्तमहस्ते बभूव वेदनो नमस्ते अश्वायुधाय नाथनाय धृष्णवे परिभेधन्वनो हेतिरस्मान् पृणक्त्व विश्वतः नमस्ते अस्तु भगवते